पादुकासहस्रं पद्धति 2 समाख्यापद्धतिः अनुष्टुप् वन्दे विष्णुपदासकृतं तं ऋषिं तां च पादुकां यथार्था षठजित्संज्ञा मच्चित्तविजयाद्ययोः वसन्तमालिका द्रविडोपनिषन्निवेशशून्यानपि लक्ष्मीरमणाय रोचयिष्यन् ध्रुवमाविशति स्म पादुकात्मा षटकोपस्वयमेव माननीयः नियतं मणिपादुके दधानः समुनिस्ते षटकोप इत्यभिज्ञां त्वदुपाश्रितपादजातवंशप्रतिपत्यै परमादतानरूपम् मुनिना मणिपादुके त्वया च प्रथिताभ्यां षटकोपसञ्चयैव द्वितयं सकलोपजीव्यमासीत् प्रथमेन श्रुतिरन्यतस्तदर्थः उपजाति आकर्ण्यकर्णामृतमात्मवन्तो गाथासहस्रं षटकोपसूरेः मञ्जुप्रणादां मणिपादुके त्वां तदेकनामानमनुस्मरन्ति यः सप्तपर्वव्यवधानतुङ्गां शेषत्वकाष्ठामभजन्मुरारेः तस्यापि नामोद्वहनात् त्वयासौ लघूकृतोऽभूच्छटकोपसूरिः वसन्ततिलकम् शय्यात्मना मधुरिपोरसि शेषभूता पादाश्रयेण च पुनर्द्विगुणीकृतं तत् भूयो विभागवदशेषतया तदेव व्यङ्क्तुं पदावनिषठारिपदं बिभर्षि पद्येन देवि षटकोपमुनिस्तवासीत् तस्यापि नामवहनान्मणिपादुके त्वं शेषी बभूव युवयोरपि शेषशायी शेषं त्वशेषमपि शेषपदे स्थितं वः मन्दाक्रान्ता विन्ध्यस्तम्भादविहदगतेर्विश्वगाचान्दसिन्धोः कुम्भीसूनोरसुरकबलग्रासिनः स्वैरभाषा नित्यं जादा षठरिपुतनोर्निष्पदन्ती मुखात्ते प्राचीनानां श्रुतिपरिषदां पादुके पूर्वगण्या गीति षटकोप इति समाख्या तव रङ्गधुरीणपादुके युक्ता सूते सहस्रमेवं सूक्ति स्वयमेव यन्मया भवति इति कवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य श्रीमद्वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे समाख्या पद्धतिर्द्वितीया।